ऋषयवोचुः जितं जितं ते जितयज्ञभावनात् त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्तेषु निनिल्युरध्वरा तस्मै नमः कारणसूकराय ते। रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम्। छन्दांसि यस्य त्वचि बहिर्रोमस्वाज्यं दृशि त्वन्घ्रिषु चातुर्होत्रम्। सृक्तुण्डाश्रीत्सुव ईशनासयोरिडोदरे चमसा कर्णरन्ध्रे। प्राशित्रमासीग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोपसद शिरोधरं त्वं प्रायणीयोदयनीयदंष्ट्रः। जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतो सभ्यावसत्यं चितयोऽसवोहिते। सोमस्तुरेत सवनान्यवस्थिति संस्था विभेतास्तव देवधातवः। सत्राणि सर्वाणि शरीर सन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः। नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने। वैराग्यभक्त्यात्मजयानुभवितज्ञानाय विद्यागुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधर भूः स भूधरा। यथा वन्नानि सरतो दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी। त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दता धृतेन ते। चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता। विधेम चासि नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणवधाः। कश्रद्धधीतान्य तमस्तव प्रभो रसाङ्गताय भुव बुद्विबर्हणम्। न विस्मयोऽसौ त्वयि विश्वविस्मये यो मायमेदं ससृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपुर्जनस्तपसत्यनिवासिनो वयम्। सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः। स वै बत भ्रष्टमतिस्तवैषतेयः कर्मणां पारमपारकर्मणः। यद्योगमायागुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिशम्। इति श्रीमद्भागवत पुराणान्तर्गतं वराहस्तोत्रं सम्पूर्णम्। మీకు మా వీడియోస్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ క్లిక్ చేయడం మర్చిపోకండి.